ॐ श्रीगणेशाय नमः। घृणिसूर्याय नमः। सूर्यमाहात्म्यम्। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदैवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदैवः कैर्न पूज्यते तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं वध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितु श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतं। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितं। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितुः श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतम्। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितम्। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितुः श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतम्। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितम्। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदेवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते स्मर्यते स्माद्विश्व सृष्टिः सवितुः श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतम्। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितम्। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदैवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः। यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते। स्मर्यते स्माद्विश्व सृष्टिः सवितुः श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतम्। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितम्। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदैवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः। ॐ यस्योदयास्तसमये शिवाद्या अपि चाञ्जलिं बध्नन्ति विश्वसाक्षी स प्रत्यक्षः श्रूयते रविः। यदधीना कालगतिर्यदधीना क्रिया समाः। यन्मन्त्रेण द्विजत्वाप्तिर्यन्मन्त्रेण कृतार्थता। लौकिक्यपि व्यवहृतिर्यत्प्रसादात् प्रवर्तते। स्मर्यते स्माद्विश्व सृष्टिः सवितुः श्रूयतेऽपि च। जगतस्थस्तुषश्चात्मा सूर्यस्तं बहुधा जगुः। मूर्तामूर्तं जगत्सर्वं प्राणापानात्मकं श्रुतम्। प्राणः सूर्योपरश्चन्द्रस्तयोः सर्वं प्रतिष्ठितम्। श्रीसूर्यकिरणावेशात् चन्द्रस्यापि च चन्द्रता। अतश्चन्द्रो न भिन्नोऽस्मात् सूर्यः सकलात्मकः। यं विना जगदाद्यं मे सदैवः कैर्न पूज्यते। तमोमुं ग्रसतीत्येष दृष्टवादो न तात्विकः। तस्माद्भक्तेष्टदो देवो वरोऽर्कश्चापराजितः।